श्री विष्णु भुजङ्गप्रयात स्तोत्रम्। चिदंशं विभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्मयं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं जगज्जीवनं ज्योतिरानन्दरूपम् अधिगदेशकालव्यवच्छेदनीयं त्रयीवक्तियं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मके शक्तियुक्ते गुणाहस्करे वह्निबिम्बार्धमध्ये समासीनमोकङ्कणिकेष्टराब्जे समानोदितानेकसूर्येन्दुकोटि प्रभापूरतुल्यद्वितीं दुर्निरीक्ष्यं न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदानन्दसंवित्स्वरूपं सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिता कुञ्चितस्निग्धकेशं स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसं लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागचोराधरं चारुहासम् अलिव्याकुलामौलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारं सुरत्नाङ्गदैरन्वितं बाहुदण्डैश्चतुर्भिश्चलत्कङ्कणालङ्कृताग्रै उदारोदरालङ्कृतं पीतवस्त्रं पदद्वन्द्वनिर्धूतपदमाभिरामं स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुन्धेन्द्रियाश्व दुरापं नरो याति संसारपारं परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रियाशा तु कुम्भद्वितिस्नग्धकान्त्या धरण्या च दुर्वादरश्यामलाङ्घ्या कलत्रद्वयेनामुना तोषिताय त्रिलोकीगृहस्थाय विष्णो नमस्ते। शरीरं कलत्रं श्रुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य हा कष्टमेको गमिष्यामि दुःखेन दूरं किलाहं जरेयं पिशाचीवहा जीवतो मे वसामक्तिरक्तं च मांसं बलं च अहो देव सीदामि दीनानुकम्पिन् किमद्यापि हन्त त्वयोदासितव्यं कफव्याहतोष्णो लवणश्वासवेग व्यथा विस्फुरत सर्वमर्मास्ति बन्धां विचिन्त्याहमन्त्यामसङ्ख्यामवस्थां बिभेमि प्रभो किं करोमि प्रसीद लपन्नच्युतानन्त गोविन्द विष्णो मुरारे हरे नाथ नारायणेति यथानुस्मरस्यामि भक्त्या भवन्तं तथा मे दयाशीलदेव प्रसीद। भुजङ्गप्रयातं पठेद्यस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे समोहं विहायासु युष्मत्प्रसादात् समाश्रित्य योगं व्रजत्यच्युतं त्वाम्। चिदंशं विभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्मयं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं। जगज्जीवनं ज्योतिरानन्दरूपम् अदिग्देशकालव्यवच्छेदनीयं त्रयीभक्ति यं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मके शक्तियुक्ते गुणाहस्करे वह्निबिम्बार्धमध्ये समासीनमोकङ्कणिकेष्टराब्जे समानोदितानेकसूर्येन्दुकोटि प्रभापूरतुल्यद्वितीं दुर्निरीक्ष्यं न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदानन्दसंवित्स्वरूपं सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिता कुञ्चितस्निग्धकेशं स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसं लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागचोराधरं चारुहासम् अलिव्याकुलामौलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारं सुरत्नाङ्गदैरन्वितं बाहुदण्डैश्चतुर्भिश्चलत्कङ्कणालङ्कृताग्रै उदारोदरालङ्कृतं पीतवस्त्रं पदद्वन्द्वनिर्धूतपदमाभिरामं स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुन्धेन्द्रियाश्व दुरापं नरो याति संसारपारं परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रियाशा तु कुम्भद्वितिस्नग्धकान्त्या धरण्या च दुर्वादरश्यामलाङ्घ्या कलत्रद्वयेनामुना तोषिताय त्रिलोकीगृहस्थाय विष्णो नमस्ते। शरीरं कलत्रं श्रुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य हा कष्टमेको गमिष्यामि दुःखेन दूरं किलाहं जरेयं पिशाचीव हा जीवतो मे वसामक्तिरक्तं च मांसं बलं च अहो देव सीदामि दीनानुकम्पिन् किमद्यापि हन्त त्वयोदासितव्यं कफव्याहतोष्णो लवणश्वासवेग व्यथा विस्फुरत् सर्वमर्मास्ति बन्धां विचिन्त्याहमन्त्यामसङ्ख्यामवस्थां बिभेमि प्रभो किं करोमि प्रसीद लपन्नच्युतानन्त गोविन्द विष्णो मुरारे हरे नाथ नारायणेति यथानुस्मरस्यामि भक्त्या भवन्तं तथा मे दयाशीलदेव प्रसीद। भुजङ्गप्रयातं पठेद्यस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे समोहं विहायासु युष्मत्प्रसादात् समाश्रित्य योगं व्रजत्यच्युतं त्वां। चिदं संविभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्म यं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं जगज्जीवनं ज्योतिरानन्दरूपम् अदिग्देशकालव्यवच्छेदनीयं त्रयीभक्ति यं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मके शक्तियुक्ते गुणाहस्करे वह्निबिम्बार्धमध्ये समासीनमो कङ्कणिकेष्टराब्जे समानोदितानेकसूर्येन्दुकोटि प्रभापूरतुल्यद्वितिं दुर्निरीक्ष्यं न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदानन्दसंवित्स्वरूपं सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिता कुञ्चितस्निग्धकेशं स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसं लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागचोराधरं चारुहासम् अलिव्याकुलामौलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारं सुरत्नाङ्गदैरन्वितं बाहुदण्डैश्चतुर्भिश्चलत्कङ्कणालङ्कृताग्रै उदारोदरालङ्कृतं पीतवस्त्रं पदद्वन्द्वनिर्धूतपदमाभिरामं स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुन्धेन्द्रियाश्व दुरापं नरो याति संसारपारं परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रियाशा तु कुम्भद्वितिस्नग्धकान्त्या धरण्या च दुर्वादरश्यामलाङ्घ्या कलत्रद्वयेनामुना तोषिताय त्रिलोकीगृहस्थाय विष्णो नमस्ते। शरीरं कलत्रं श्रुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य हा कष्टमेको गमिष्यामि दुःखेन दूरं किलाहं जरेयं पिशाची वहा जीवतो मे वसामक्तिरक्तं च मांसं बलं च अहो देव सीदामि दीनानुकम्पिन् किमद्यापि हन्त त्वयोदासितव्यं कफव्याहतोष्णो लवणश्वासवेग व्यथा विस्फुरत सर्वमर्मास्ति बन्धां विचिन्त्याहमन्त्यामसङ्ख्यामवस्थां बिभेमि प्रभो किं करोमि प्रसीद लपन्नच्युतानन्त गोविन्द विष्णो मुरारे हरे नाथ नारायणेति यथानुस्मरस्यामि भक्त्या भवन्तं तथा मे दयाशीलदेव प्रसीद। भुजङ्गप्रयातं पठेद्यस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे समोहं विहायासु युष्मत्प्रसादात् समाश्रित्य योगं व्रजत्यच्युतं त्वां। चिदंसं विभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्मयं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं जगज्जीवनं ज्योतिरानन्दरूपम् अधिगदेशकालव्यवच्छेदनीयं त्रयीवक्तियं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मके शक्तियुक्ते गुणाहस्करे वह्निबिम्बार्धमध्ये समासीनमो कङ्कणिकेष्टराब्जे समानोदितानेकसूर्येन्दुकोटि प्रभापूरतुल्यद्वितिं दुर्निरीक्ष्यं न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदानन्दसंवित्स्वरूपं सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिता कुञ्चितस्निग्धकेशं स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसं लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागचोराधरं चारुहासम् अलिव्याकुलामौलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारं सुरत्नाङ्गदैरन्वितं बाहुदण्डैश्चतुर्भिश्चलत्कङ्कणालङ्कृताग्रै उदारोदरालङ्कृतं पीतवस्त्रं पदद्वन्द्वनिर्धूतपदमाभिरामं स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुन्धेन्द्रियाश्वा दुरापं नरो याति संसारपारं परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रियाशा तु कुम्भद्वितिस्नग्धकान्त्या धरण्या च दुर्वादरश्यामलाङ्घ्या कलत्रद्वयेनामुना तोषिताय त्रिलोकीगृहस्थाय विष्णो नमस्ते। शरीरं कलत्रं श्रुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य हा कष्टमेको गमिष्यामि दुःखेन दूरं किलाहं जरेयं पिशाचीवहा जीवतो मे वसामक्तिरक्तं च मांसं बलं च अहो देव सीदामि दीनानुकम्पिन् किमद्यापि हन्त त्वयोदासितव्यं कफव्याहतोष्णो लवणश्वासवेग व्यथा विस्फुरत् सर्वमर्मास्ति बन्धां विचिन्त्याहमन्त्यामसङ्ख्यामवस्थां बिभेमि प्रभो किं करोमि प्रसीद लपन्नच्युतानन्त गोविन्द विष्णो मुरारे हरे नाथ नारायणेति यथानुस्मरस्यामि भक्त्या भवन्तं तथा मे दयाशीलदेव प्रसीद। भुजङ्गप्रयातं पठेद्यस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे समोहं विहायासु युष्मत्प्रसादात् समाश्रित्य योगं व्रजत्यच्युतं त्वा।